ॐ श्रीदत्ताय नमः ॐ देवदत्ताय नमः ॐ ब्रह्मदत्ताय नमः ॐ विष्णुदत्ताय नमः ॐ शिवदत्ताय नमः ॐ अत्रिदत्ताय नमः य नमः ॐ अत्रिवरदाय नमः ॐ अनसूयाय नमः ॐ अनसूयासूनवे नमः ॐ अवधूताय नमः ॐ धर्माय नमः धर्मपरायणाय धर्मपतये नमः ॐ सिद्धाय नमः ॐ सिद्धिदाय नमः ॐ सिद्धिपतये नमः ॐ सिद्धसेविताय नमः ॐ गुरवे नमः ॐ गुरुगम्याय नमः गुरोर्गुरुतराय नमः ॐ गरिष्ठाय नमः ॐ वरिष्ठाय नमः ॐ महिष्ठाय नमः ॐ महात्मने नमः ॐ योगाय नमः ॐ योगगम्याय नमः योगदीशकराय नमः ॐ योगपतये नमः ॐ योगीशाय नमः ॐ योगधीशाय नमः ॐ योगपरायणाय नमः ॐ योगिध्येयाङ्ग्रिपङ्कजाय नमः ॐ दिगम्बराय नमः ॐ दिव्याम्बराय नमः ॐ पीताम्बराय नमः ॐ श्वेताम्बराय नमः ॐ चित्राम्बराय नमः ॐ बालाय नमः ॐ बालवीर्याय नमः ॐ कुमाराय नमः ॐ किशोराय नमः ॐ कन्दर्पमोहनाय नमः ॐ अर्धाङ्गलिङ्गिताङ्गनाय नमः ॐ सुरागाय नमः ॐ विरागाय नमः ॐ वीतरागाय नमः ॐ अमृतवर्षिणे नमः ॐ उग्राय नमः ॐ अनुग्ररूपाय नमः ॐ स्थविराय नमः स्तवीयसे नमः ॐ शान्ताय नमः अघोराय नमः ॐ गूडाय नमः ऊर्ध्वरेतसे नमः ॐ एकवक्त्राय नमः ॐ अनेकवक्त्राय नमः ॐ द्विनेत्राय नमः ॐ त्रिनेत्राय नमः द्विभुजाय नमः ॐ षड्भुजाय नमः ॐ अक्षमालिने नमः ॐ कमण्डलधारिणे नमः ॐ शूलिने नमः डमरुधारिणे नमः ॐ शङ्किने नमः ॐ गदिने नमः ॐ मुनये नमः ॐ मौनिने नमः ॐ श्रपाय नमः ॐ सर्वरूपाय नमः ॐ सहस्रशिरसे नमः ॐ सहस्राक्षाय नमः सहस्रबाहवे नमः ॐ सहस्रायुधाय नमः ॐ सहस्रपादाय नमः ॐ सहस्रपद्मार्चिताय नमः ॐ पद्महस्ताय नमः ॐ पद्मपादाय नमः पद्मनाभाय नमः ॐ पद्ममालिने नमः ॐ पद्मगर्बारुणाक्षाय नमः ॐ पद्मकिञ्जल्कवर्चसे नमः ॐ ज्ञानिने नमः ॐ ज्ञानगम्याय नमः विज्ञानमूर्तये नमः ॐ ध्यानिने नमः ॐ ध्याननिष्ठाय नमः ॐ ध्यानसिमितमूर्तये नमः ॐ धूलिधूसरिथाङ्गाय नमः ॐ चन्दनलिप्तमूर्तये नमः ॐ स्मोद्धूलितदेहाय नमः ॐ दिव्यगन्धानुलेपिने नमः ॐ प्रसन्नाय नमः ॐ प्रमत्ताय नमः ॐ प्रकृष्टार्धप्रदाय नमः ॐ अष्टैश्वर्यप्रदाय नमः ॐ वरदाय नमः ॐ वरीयसे नमः ॐ ब्रह्मणे नमः ॐ ब्रह्मरूपाय नमः ॐ विष्णवे नमः ॐ विश्वरूपिणे नमः ॐ शङ्कराय नमः ఓం ఓం ఆత్మనే అంతరాత్మనే ఓం పరమాత్మనే శ్రీ దత్తాత్రేయ అష్టోత్తర శతనామావళీ సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి ఆఫర్ ప్రోడక్ట్స్ కోసం డిస్క్రిప్షన్లో నా టెలిగ్రామ్ లింక్ని క్లిక్ చేయండి